प्रिय मित्रों नमस्कार। आज श्री कृष्ण जन्माष्टमी है। आज के दिन भगवान बालकृष्ण की पूजा की जाती है। इस वीडियो में हम बालकृष्ण सहस्त्र नाम स्तोत्र का पाठ करेंगे। इस स्तोत्र को श्रवण करने से भगवान की कृपा प्राप्त होती है। आइए पाठ शुरू करते हैं। नारद पंचरात्रे ज्ञानामृतसारे चतुर्थरात्रे अष्टमोऽध्यायः। श्रीपार्वत्युवाच भगवन् सर्वदेवेश देवदेव जगद्गुरो कथितं कवचं दिव्यं बालगोपालरूपिणं श्रुतं मया तव मुखात् परं कौतूहलं मम इदानीं श्रोतुमिच्छामि गोपालस्य परमात्मनः सहस्रं नाम्नां दिव्यानाम् अशेषेणानुकीर्तय तमेव शरणं नाथ त्राहि मां भक्तवत्सल। यदि स्नेहोऽस्ति देवेश मां प्रति प्राणवल्लभ केन प्रकाशितं पूर्व कुत्र किं वा कदा क्वनु पिबतो अच्युत पीयूषं न मेत्रास्ति निरामता। श्रीमहादेव उवाच श्रीबालकृष्णस्य सहस्रनाम्नः स्तोत्रस्य कल्पाख्यसुरद्रुमस्य व्यासो वदत्यखिलशास्त्रनिदेशकर्ता शृण्वन् सुखं मुनिगणेषु सुरर्षिवर्यः पुरा महर्षयः सर्वे नारदं दण्डके वने जिज्ञासान्ते स्म भक्त्या च गोपालस्य परमात्मनः नाम्नः सहस्रं परमं शृणु देवि समासतः। श्रुत्वा श्रीबालकृष्णस्य नाम्नः साहस्रकं प्रिये व्यपैति सर्वपापानि ब्रह्महत्यादिकानि च कलौ बालेश्वरो देवः कलौ वृन्दावनं वनं कलौ गङ्गौ मुक्तिदात्री कलौ गीतापरागतिः नास्ति यज्ञादिकार्याणि हरेर्नामैव केवलं कलौ विमुक्तये नृणां नास्त्येव गतिरन्यथा। विनियोगः अस्य श्रीबालकृष्णस्य सहस्रनामस्तोत्रस्य नारद ऋषिः श्रीबालकृष्णो देवता पुरुषार्थसिद्धये जपे विनियोगः। बालकृष्णः सुराधीशो भूतावासो ब्रजेश्वरः ब्रजेन्द्रनन्दनो नन्दी व्रजाङ्गनविहारणः गोगोपगोपिकानन्दकारको भक्तिवर्धनः गोवत्सपुच्छसङ्कर्ष जातानन्दभरो जयः रिङ्गमाणगतिः श्रीमानतिभक्तिप्रकाशनः धूलिधूसरसर्वाङ्गो घटीपीतपरिच्छदः पुरटाभरणः श्रीशो गतिर्गतिमतां सदा योगीशो योगवन्द्याश्च योगाधीशो यशः प्रदः यशोदानन्दनः कृष्णो गोवत्सपरिचारकः गवेन्द्रश्च गवाक्षश्च गवाध्यक्षो गवाम्पतिः गवेशश्च गवीशश्च गोचारणपरायणः गोधूलिधामप्रियको गोधूलीकृतभूषणः गोरास्यो गोरसासो गोरसाञ्चितधामकः गोरसास्वादको वैद्यो वेदातीतो वसुप्रदः विपुलांशो रिपुहरो विक्षरो जयदो जयः जगद्वन्द्यो जगन्नाथो जगदाराध्यपादकः जगदीशो जगत्कर्ता जगत्पूज्यो जयारिः जयतां जयशीलश्च जयातीतो जगद्बलः जगद्धर्ता पालयिता पाता धाता महेश्वरः राधिकानन्दनो राधा प्राणनाथो रसप्रदः राधा भक्तिकरः शुद्धो राधाराध्यो रमाप्रियः गोकुलानन्ददाता च गोकुलानन्दरूपधृक् गोकुलेश्वर कल्याणो गोकुलेश्वरनन्दनः गोलोकाभिरितः सृग्वी गोलोकेश्वरनायकः नित्यं गोलोकवसतिर्नित्यं गोगोपनन्दनः गणेश्वरो गणाध्यक्षो गणानां परिपूरकः गुणागुणोत्करो गण्यो गुणातीतौ गुणाकरः गुणप्रियो गुणाधारो गुणाराध्यो गणाग्रणी गणनायको विघ्नहरो हेरम्बः पार्वतीसुतः पर्वताधिनिवासी च गोवर्धनधरो गुरुः
गोवर्धनपतिः शान्तो गोवर्धनविहारकः गोवर्धनो गीतगतिर्गवाक्षो गोवृक्षेक्षणः गभस्तिनेमिर्गीतात्मा गीतगम्यो गतिप्रदः गवामयो यज्ञनेमिर्यज्ञाङ्गो यज्ञरूपधृक् यज्ञप्रियो यज्ञहर्ता यज्ञगम्यो यजुर्गतिः यज्ञाङ्गो यज्ञगम्यस्य यज्ञप्रास्यो विमत्सरः यज्ञान्कृत यज्ञगुणो यज्ञातीतो यजुप्रियः मनुर्मन्वादिरूपे च मनवन्तरविहारकः मनुप्रियो मनोर्वंशधारी माधवमापतिः मायाप्रियो महामायो मायातीतो मयान्तकः मायाभिगामी मायाख्यो महामायावरप्रदः महामायाप्रदो मायानन्दो मायेश्वरः कविः करणं कारणं कर्ता कार्यं कर्म क्रियामतिः कार्यतीतो गवां नाथो जगन्नाथो गुणाकरः विश्वरूपो विरूपाख्यो विद्यानन्दो वसुप्रदः वासुदेवो विशिष्टेशो वाणीशो वाक्यतिर्महः वासुदेवो वसुश्रेष्ठो देवकीनन्दनो रिहा वसुपाता वसुपतिर्वसुधा परिपालकः कंसारिः कंसहन्ता च कंसाराध्यो गतिर्गवां गोविन्दो गोमतां पालो गोपनारी जनाधिपः गोपीरतो रुरुनखधारी हारी जगद्गुरुः जानुजङ्घान्तरालश्च पीताम्बरधरो हरिः हयङ्गवेन सम्भोक्ता पायसासो गवां गुरुः ब्रह्मण्डो ब्रह्मणाराध्यो नित्यं गो विप्रपालकः भक्तप्रियो भक्तलभ्यो भक्त्यातीतो भुवां गतिः भूलोकपाता हर्ता च भूगोलपरिचिन्तकः नित्यं भूलोकवासी च जनलोकनिवासकः तपोलोकनिवासी च वैकुण्ठोऽभीष्टसस्रवाः विकुण्ठवासी वैकुण्ठवासी हासी रसप्रदः रसिका गोपिकानन्ददायको बालधृग्वपुः यशस्वी यमुनातीरापुलिनेतीव मोहनः वस्त्रहर्ता गोपिकानां मनोहारी वरप्रदः दधिभक्षोदयाधारो दाता पाता हृताहृतः मण्डपो मण्डलाधीशो राजराजेश्वरो विभुः विश्वधृग्विश्वभुग्विश्वपालको विश्वमोहनः विद्वत्प्रियो वीतहव्यो हव्यगव्यकृतासनः काव्यभुक्पितृवर्ती च काव्यात्मा कव्यभोजनः रामो विरामो रतिदो रतिर्भर्ता रतिप्रियः प्रद्युम्नो क्रूरदम्यश्च क्रूरात्मा क्रूरमर्दनः कृपालुश्च दयालुश्च सयालुः सरितां पतिः नदीनदविधाता च नदीनदाविहारकः सिन्धु सिन्धुप्रियो दान्तः शान्तः कान्तः कलानिधिः सन्न्यासकृत्सतां भर्ता साधुच्छिष्टकृताशनः साधुप्रियः साधुगम्यो साध्वाचारनिसेवकः जन्मकर्मफलत्यागी योगी भोगी मृगीपतिः मार्गातीतो योगमार्गो मार्गमाणो महोरविः रविलोचनो रवेरङ्गभागी द्वादशरूपधृक् गोपालो बालगोपालो बालकानन्ददायकः बालकानां पतिः श्रीशो विरतिः सर्वपापिनां श्रीलः श्रीमान् श्रीयुतश्च श्रीनिवासः श्रियः पतिः श्रीदः श्रीशः श्रियः कान्तो रमाकान्तो रमेश्वरः श्रीकान्तो धरणीकान्त उमाकान्तप्रियः प्रभुः इष्टभिलाषी वरदो वेदगम्यो दुराशयः दुःखहर्ता दुःखनाशो भवदुःखनिवारकः यथेच्छाचारनिरतो यथेच्छाचारसुरप्रियः यथेच्छालाभसन्तुष्टो यथेच्छस्य मनोन्तरः नवीननिरदाभासो नीलाञ्जनचयप्रभः नवदुर्दिनमेघामो नवमेघच्छविः क्वचित् स्वर्णवर्णो न्यासधारो द्विभुजो बहुबाहुकः किरीटधारी मुकुटिमूर्तिपञ्जरसुन्दरः मनोरथपथातीर्थकारको भक्तवत्सलः कण्डवान्नभोक्ता कपिलो कपिशो गरुडात्मका
सुवर्णवर्णो हेमामः पूतनान्तक इत्यापिः पूतनास्तनपाता च प्राणान्तकरणो रिपुः वत्सनासो वत्सपालो वत्सेश्वरवसोत्तमः हेमाभो हेमकण्ठश्च श्रीवत्सः श्रीमतां पतिः सनन्दनपथाराध्यो पातुर्धातुर्मतां पतिः सनत्कुमारयोगात्मा सनकेश्वररूपधृक् सनातनपदोदाता नित्यं चैव सनातनः भाण्डीरवनवासे च श्रीवृन्दावननायकः वृन्दावनेश्वरी पूज्यो वृन्दारण्यविहारकः यमुनातीरगोधेनुपालको मेघमन्मथः कन्दर्पदर्पहरणो मनोनयननन्दनः बालकेलिप्रियः कान्तो बालक्रीडापरिच्छदः बालकानां रक्षको बालः क्रीडाकौतुककारकः बाल्यरूपधरो धन्वी धानुष्की शूलधृग्विभुः अमृतांशोऽमृतवपुः पीयूषपरिपालकः पीयूषपायी पैरव्यानन्दनो नन्दिवर्धनः श्रीदामांशुकपाता च श्रीदामपरिभूषणः वृन्दारण्यप्रियः कृष्णः किशोरकान्तरूपधृक् कामराजः कलातीतो योगिनां परिचिन्तकः वृषेश्वरः कृपापालो गायत्रीगतिवल्लभः निर्वाणदायको मोक्षदायी वेदविभागकः वेदव्यासप्रियो वैद्यो वैद्यानन्दप्रियः शुभः सुखदेवो गयानाथो गयासुरगतिप्रदः विष्णुर्जिष्णुर्गरिष्ठश्च स्थविष्टास्थवीयसां वरिष्ठश्च यविष्ठश्च भूयिष्ठश्च भुवः पतिः दुर्गतिर्नाशको दुर्गापालको दुष्टनाशकः कालीयसर्पदमनो यमुना निर्मलोदकः यमुनापुलिने रम्ये निर्मले पावनोदके वसन्तु बालगोपालरूपधारी गिरां पतिः वाग्दाता वाक्प्रदो वाणीनाथो ब्राह्मणरक्षकः ब्रह्मण्डे ब्रह्मकृद्ब्रह्म ब्रह्मकर्मप्रदायकः ब्रह्मण्डदेवो ब्रह्मण्ड्यदायको ब्राह्मणप्रियः स्वस्तिप्रियो स्वस्थधरो स्वस्थनाशो धियां पतिः क्वणन्नूपुरधृग्विश्वरूपे विश्वेश्वरः शिवः शिवात्मको बाल्यवपुः शिवात्मा शिवरूपधृक् सदाशिवप्रियो देवः शिववन्द्यो जगत्शिवः गोमध्यवासी गोवासी गोपगोपी मनोन्तरः धर्मो धर्मधुरीणश्च धर्मरूपो धराधरः सोपार्जितयशाः कीर्तिर्वर्धनो नन्दिरूपकः देवहूतिज्ञानदाता योगसाङ्ख्यनिवर्तकः तृणावर्तप्राणहारी शकटासुरभञ्जनः प्रलम्बहारी रिपुः तथा धेनुकमर्दनः अरिष्टानाशनो चिन्त्यः केशिः केशिनाशनः कंकः कंसः कंसनाशनो रिपुनाशनः यमुनाजलकल्लोलदर्शी हर्षी प्रियं वदः स्वच्छन्दहारी यमुनाजलहारी सुरप्रियः लीलाधृतवपुः केलीकारको धरणीधरः गोप्ता गरिष्ठो गदिदो गतिकारी गयेश्वरः शोभाप्रियः शुभकरो विपुल श्रीप्रतापनः केशिदैत्यहरो दात्री दाता धर्मार्थसाधनः त्रिसामा त्रिकृत्सामः सर्वात्मा सर्वदीपनः सर्वज्ञः सुगतो बुद्धो बौद्धरूपी जनार्दनः दैत्यारिः पुण्डरीकाक्षः पद्मनाभोच्युतोषितः पद्माक्षः पद्मजाकान्तो गरुडासनविग्रहः गरुत्मतधरो धेनुपालकः सुप्तविग्रहः आर्तिहा पापहा नेहा भूतिहा भूतिवर्धनः वाञ्छाकल्पद्रुमः साक्षान्मेधावी गरुडध्वजः नीलश्वेतः सितः कृष्णो गौरः पीताम्बरच्छदः भक्तार्तिनाशनो गीर्णः शीर्णो जीर्णतनुच्छदः बलिप्रियो बलिहरो बलिबन्धनतत्परः वामनो वामदेवश्च दैत्यारिः कञ्जलोचनः उदीर्णः सर्वतो गोप्ता योगगम्यः पुरातनः
नारायणो नरवपुः कृष्णार्जुनवपुर्धरः त्रिनाभिस्त्रिवृतां सेव्यो युगातीतो युगात्मकः हंसो हंसी हंसवपुर्हंसरूपी कृपामयः हरात्मको हरवपुर्हरभावनतत्परः धर्मरागो यमवपुस्त्रिपुरान्तकविग्रहः युधिष्ठिरप्रियो राज्यदाता राजेन्द्रविग्रहः इन्द्रयज्ञहरो गोवर्धनधारी गिराम्पतिः यज्ञभुग्यज्ञकारी च हितकारी हितान्तकः अक्रूरवन्द्यो विश्वधृग् अश्वहारी हयास्यकः हयग्रीवः स्मितमुखो गोपीकान्तोरुणध्वजः निरस्तसाम्यातिशयः सर्वात्मा सर्वमण्डनः गोपीप्रीतिकरो गोपीमनोहारी हरिर्हरिः लक्ष्मणो भरतो रामः शत्रुघ्नो नीलरूपकः हनुमज्ज्ञानदाता च जानकी वल्लभो गिरिः गिरिरोपो गिरिमखो गिरियज्ञप्रवर्तकः भवाब्धिपोतः शुभकृत् शुभभुक्शुभवर्धनः वरारोही हरिमुखो मण्डूकगतिलालसः नेत्रबद्धक्रियो गोपबालको बालको गुणः गुणार्णवप्रियो भूतनाथो भूतात्मकश्च सः इन्द्रजिद्भयदाता च यजुषां परिरम्पतिः गीवार्णवन्द्यो गीवार्णगतिरिष्टो गुरुर्गतिः चतुर्मुखस्तुतिमुखो ब्रह्मनारदसेवितः उमाकान्तधियाराध्यो गणनागुणसीमकः सीमान्तमार्गो गणिका गणमण्डलसेवितः गोपीदृक्पद्ममधुपो गोपीदृग्मण्डलेश्वरः गोप्यालिङ्गनकृद्गोपीहृदयानन्दकारकः मयूरपिच्छशिखरः कङ्कणाङ्गदभूषणः स्वर्णचम्पकसन्दोलः स्वर्णनूपुरभूषणः स्वर्णताटङ्ककर्णश्च स्वर्णचम्पकभूषितः चूडाग्रार्पितरत्नेन्द्रसारः स्वर्णाम्बरच्छदः आजानुबाहुः सुमुखो जगज्जननतत्परः बालक्रीडातिचपलो भाण्डीरवननन्दनः महासालः श्रुतिमुखो गङ्गाचरणसेवनः गङ्गाम्बुपादः करजाकर्तो याजलेश्वरः गण्डकीतीरसम्भूतो गण्डकीजलमर्दनः शालग्रामः शालरूपी शशिभूषणभूषणः शशिपादः शशिनखो वरार्हो युवतीप्रियः प्रेमपदः प्रेमलभ्यो भक्त्यातीतो भवप्रदः अनन्तसायी शवकृच्छयनो योगनीश्वरः पूतनाशकुनिप्राणहारको भवपालकः सर्वलक्षणलक्षण्यो लक्ष्मीमान् लक्ष्मणाग्रजः सर्वान्तकृत् सर्वगुह्य सर्वातीतो सुरान्तकः प्रातरासनसम्पूर्णो धरणीरेणुगुण्ठितः इज्यो महेज्य सर्वेज्य इज्यरूपी इज्यभोजनः ब्रह्मार्पणपरो नित्यं ब्रह्माग्निप्रीतिलालसः मदनो मदनाराध्यो मनोमथनरूपकः नीलाञ्चिताकुञ्चितको बालवृन्दविभूषितः स्तोकक्रीडापरो नित्यं स्तोकभोजनतत्परः ललिता श्यामा लता वन्दिपादकः श्रीमती प्रियकारी च श्रीमत्यापादपूजितः श्रीसंसेवितपादाब्जो वेणुवाद्यविशारदः शृङ्गवेत्रकरो नित्यं शृङ्गवाद्यप्रियः सदा बलरामानुजः श्रीमान् गजेन्द्रस्तुतपादकः हलायुधः पीतवासा नीलाम्बरपरिच्छदः गजेन्द्रवक्त्रो हेरम्बो ललनाकुलपालकः रासक्रीडाविनोदश्च गोपीनयनहारकः बलप्रदो बीतभयो भक्तार्तिपरिनाशनः भक्तिप्रियो भक्तिदाता दामोदर इभस्पतिः इन्द्रदर्पहरोऽनन्तो नित्यानन्दश्चिदात्मकः चैतन्यरूपश्चैतन्यश्चेतनागुणवर्जितः अद्वैताचारनिपुणोऽद्वैतः परमनायकः शिवभक्तिप्रदो भक्तो भक्तानामन्तराशयः विद्वत्तमो दुर्गतिः पुण्यात्मा पुण्यपालकः
ज्येष्ठः श्रेष्ठः कनिष्ठश्च निष्ठोत्तिष्ठ उमापतिः सुरेन्द्रवन्द्यचरणो गोत्रः गोत्रवर्जितः नारायणप्रियो नारशायी नारदसेवितः गोपालबालसंसेव्यः सदा निर्मलमानसः मनुमन्त्रो मन्त्रपतिर्धाता धामविवर्जितः धराप्रदो धृतिगुणो योगीन्द्रकल्पपादपः अचिन्त्यातिशयानन्दरूपी पाण्डवपूजितः शिशुपालप्रहाणे च दन्तवक्त्रनिषूदनः अनादिसादिपुरुषो गोत्री गात्रविवर्जितः सर्वापत्तारको दुर्गो दृष्टदैत्यकुलान्तकः निरन्तरः शुचिमुखो निकुम्भकुलदीपनः भानुर्हनुर्धनुः स्थाणुः कृशानुः कृतनुर्धनुः अनुर्जन्मादिरहितो जातिगोत्रविवर्जितः दावानलनिहन्ता च दनुजारिर्बकापः प्रह्लादभक्तो भक्तेष्टदाता दानवगोत्रः सुरभिर्दुग्धयो दुग्धहारी शौरिः शुचां हरिः यथेष्टदोतिसुलभः सर्वज्ञः सर्वतोमुखः दैत्यारिः कैटभारिश्च कंसारिः सर्वतापनः द्विभुजः षड्भुजो ह्यान्तर्भुजो मातलिसारथिः शेषः शेषाधिनाथश्च शेषी शेषान्तविग्रहः केतुर्धरित्री चारित्रश्चतुर्मूर्तिश्चतुर्गतिः चतुर्धा चतुरात्मा च चतुर्वर्गप्रदायकः कन्दर्पदर्पहारी च नित्यः सर्वाङ्गसुन्दरः सचेपतिर्पतिर्नेता दाता मोक्षगुरुर्द्विजः हृतस्वनाथो नाथस्य नाथः श्रीगरुडासनः श्रीधरः श्रीकरः श्रेयः पतिर्गतिरपां पतिः अशेषवन्द्यो गीतात्मा गीतागानपरायणः गायत्रीधाम सुभदो वेलामोदपरायणः धनाधिपः कुलपतिर्वसुदेवात्मजोरिह अजैकपात्सहस्राक्षो नियात्मा नित्यविग्रहः नित्यः सर्वगतः स्थाणुरजोऽग्निर्गिरिनायकः गोनायकः शोकहन्ताः कामारिः कामदीपनः विजितात्मा विधेयात्मा सोमात्मा सोमविग्रहः ग्रहरूपी ग्रहाध्यक्षो ग्रहमर्दनकारकः वैखानसः पुण्यजनो जगदादिर्जगत्पतिः नीलेन्दीवरभो नीलवपुः कामाङ्गनासनः कामबीजान्वितः स्थूलः कृशः कृशतनुर्निजः नैगमेयोऽग्निपुत्रश्च षाण्मातुरः उमापतिः मण्डूकवेशाध्यक्षश्च तथा नकुलनाशनः सिंहो हरीन्द्रः केशीन्द्रः हन्ता तापनिवारणः गिरीन्द्रजापादसेभ्यः सदा निर्मलमानसः सदाशिवप्रियो देवः शिवः सर्व उमापतिः शिवभक्तो गिरामाधिः शिवाराध्यो जगद्गुरुः शिवप्रियो नीलकण्ठः शितिकण्ठः उषापतिः प्रद्युम्नपुत्रो निषठः शठः शठधनापः धूपाप्रियो धूपदाता गुग्लव गुरुधूपितः नीलाम्बरः पीतवासा रक्तश्वेतपरिच्छदः निशापतिर्दिवानाथो देवब्राह्मणपालकः उमाप्रियो योगिमनोहारी हारविभूषितः खगेन्द्रवन्द्यपादाब्जः सेवातपपराङ्मुखः परार्थदो परपतिः परात्परतरो गुरुः सेवाप्रियो निर्गुणश्च सगुणः श्रुतिसुन्दरः देवाधिदेवो देवेशो देवपूज्यो दिवापतिः दिवः पतिर्बृहद्भानुः सेवितेप्सितदायकः गौतमाश्रमवासी च गौतमश्रीनिसेवितः रक्ताम्बरधरो दिव्यो देवीपादाब्जपूजितः सेवितार्थप्रदाता च सेवास्यव्यगिरीन्द्रजः धातुर्मनोविहारी च विधिता धातुरुत्तमः अज्ञानहन्ता ज्ञानेन्द्रवन्द्यो वन्द्यधनाधिपः अपां पतिर्जलनिधिर्धरापतिरशेषकः देवेन्द्रवन्द्यो लोकात्मा त्रिलोकात् गोपालदायको गन्धद्रको गुह्यकसेवितः निर्गुणः पुरुषातीतः प्रकृतेः पर उज्ज्वलः
कार्तिकेयो मृताहर्ता नागारिर्नागहारकः नागेन्द्रसायी धरणीपतिरादित्यरूपकः यशस्वी विगतासे च कुरुक्षेत्राधिपः शशि शशकारी शुभाचारो गीवार्णगणसेवितः गतिप्रदो नरसखः शीतलात्मा यशः पतिः विजितारिर्गणाध्यक्षो योगात्मा योगपालकः देवेन्द्रसेव्यो देवेन्द्रपापहरि यशोधनः अकिञ्चनधरः श्रीमान्नमेयात्मा महादृधृक् महाप्रलयकारी च शचीसुतजयप्रदः जनेश्वरः सर्वविधिरूपी ब्राह्मणपालकः सिंहासननिवासी च चेतनारहितः शिवः शिवप्रदो दक्षयज्ञहन्ता भृगुनिवारकः वीरभद्रभयावर्तः कालः परमनिर्वृणः उदूखलनिबद्धश्च शोकात्मा शोकनाशनः आत्मयोनिश स्वयं जातो वैखानः पापहारकः कीर्तिप्रदः कीर्तिदाता गजेन्द्रभुजपूजितः सर्वान्तरात्मा सर्वात्मा मोक्षरूपी निरायुधः उद्धवज्ञानदाता च यमलार्जुनभञ्जनः फलश्रुतिः इत्येतत्कथितं देवी सहस्रं नाम चोत्तमम् आदिदेवस्य वै विष्णोर्बालकत्वमुपेयुषः यः पठेत् पाठयेद्वापि शृणुयात् श्रावयेत् वा किं फलं लभते देवी वक्तुं नास्ति मम प्रिये शक्तिर्गोपालनां यश्च सहस्रस्य महेश्वरी ब्रह्महत्यादिकानिह पापानि च महान्ति च विलयं यान्ति देवेशि गोपालस्य प्रसादतः द्वादश्यां पौर्णमास्यां वा सप्तम्यां रविवासरे पक्षद्वये च सम्प्राप्य हरिवासनमेव वा यः पठेत् शृणुयाद्वापि न जनुस्तस्य विद्यते सत्यं सत्यं महेशानि सत्यं सत्यं न संशयः एकादश्यां शुचिर्भुक्त्वा सेव्या भक्तिर्हरेः शुभा श्रुत्वा नाम सहस्राणि नरो मुच्येत पातकात् न शठाय प्रदातव्यं धर्मध्वजिने पुनः निन्दकाय च विप्राणां देवानां वैष्णवस्य च गुरुभक्तिविहीनाय शिवद्वेषरताय च राधा दुर्गा भेदमतौ सत्यं सत्यं न संशयः यदि निन्देन्महेशानि गुरुहा भवेद्ध्रुवं वैष्णवेषु च शान्तेषु नित्यं वैराग्यरागिषु ब्राह्मणाय विशुद्धाय सन्ध्यार्चनरताय च अद्वैताचारनिरते शिवभक्तिरताय च गुरुवाक्यरतायैव नित्यं देयं महेश्वरी गोपितं सर्वतन्त्रेषु तव स्नेहात् प्रकीर्तितं नातः परतरं स्तोत्रं नातः परतरो मनुः नातः परतरो देवो युगेष्वपि चतुर्ष्वपि हरिभक्तेः परा नास्ति मोक्षश्रेणी नगेन्द्रजे वैष्णवेभ्यः परं नास्ति प्राणेभ्योऽपि प्रिया मम वैष्णवेषु च सङ्गो मे सदा भवतु सुन्दरी यस्यं वंशे क्वचिद्देवाद् वैष्णवो रागवर्जितः भवेत् तद्वंशके ये ये पूर्वे स्यः पितरस्तथा भवन्ति निर्मलास्ते हि यान्ति निर्वाणतां हरेः बहुना किमिहोक्तेन वैष्णवानन्तु दर्शनात् निर्मलाः पापरहिताः पापिनः स्युर्न संशयः कलौ बालेश्वरौ देवः कलौ गङ्गेव केवला कलौ नास्तेव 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 गतिरन्यथा। श्रीनारद पंचरात्रे ज्ञानामृतसारे श्रीबालगोपाल सहस्रनाम स्तोत्रम संपूर्णम। आज जन्माष्टमी के दिन आप इस स्तोत्र को श्रवण करें, आपके सभी दुख दूर होंगे। और यदि हमारे चैनल में नए हैं तो चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री कृष्ण।